अष्टवादने देशं संबोधयिष्यति। कोरोना विषाणु संबद्ध विषयाणां निवारण प्रयासानां च विषये स्वविचारान् प्रस्तौष्यति। निवारण प्रयासानां समीक्षार्थं प्रधानमंत्रिणा समायोजिता उच्चस्तरीया सभा। भारत देशे कोरोना संक्रमितानां संख्या 34,100। संप्रति यावत् 14 जनाः संक्रमण प्रभावेन मुक्ताः। स्वास्थ्य मंत्रिणा विषाणोः निदानम् अधिकृत्य इंदिरा गांधी अंतरराष्ट्रीय वायुपत्तन स्थलस्य समीक्षा कृता। कोरोना विषाणोः आपस्थितिम् अधिकृत्य केन्द्रीय मानव संसाधन मंत्रालयेन महत्वपूर्णः आदेशः पारितः। 31 मार्च दिनांकं यावत् विश्वविद्यालय अनुदान आयोगं केन्द्रीय माध्यमिक शिक्षा परिषदं समेत्य नैकाः परीक्षाः स्थगिताः। मूल्यांकन प्रक्रिया अपि जाता स्थगिता। अखिले अपि विश्वे कोरोना विषाणुना 12,000+ जनाः संक्रमिताः। 700+ जनानां मृत्युः। इटली देशे एकस्मिन् दिवसे सर्वाधिकाः 500 जनाः कालग्रसिताः। मेक इन इंडिया इत्यंतर्गतं रक्षाक्रय परिषदा भारतीय वायुसेनाय 83 तेजस विमानानां कृते क्रय सहमतिः प्रदत्ता। इतः परं केन्द्रीय सुरक्षा मंत्रिमंडलस्य समक्षं प्रस्तावः प्रस्तौष्यते। अभिवादये, अहमस्मि सुरेश चंद शर्मा। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विस्तरेण। प्रधानमंत्रिणा श्री नरेन्द्र मोदिना कोरोना विषाणु संक्रमण विषये समीक्षार्थं उच्चस्तरीय सभा समायोजिता। तत्र कोरोना संक्रमणात् निवारणार्थं कृतानां प्रयासानां विषये चर्चा अभूत्। एवं च प्रधानमंत्री क्राग कार्यालयेन ट्वीट माध्यमेन संसूचितं यत् प्रधानमंत्री नरेन्द्र मोदी अद्य 29 दिनांके रात्रौ 8 देशं संबोधयिष्यति। अस्मिन् अवसरे प्रधानमंत्री मोदी कोरोना संबद्ध विषयाणां निवारण प्रयासानां च विषये स्वविचारान् प्रस्तौष्यति। कोरोना विषाणोः निदानस्य कृते कृतोपायानां समीक्षार्थं केन्द्रीय स्वास्थ्य मंत्रिणा डॉक्टर हर्षवर्धनेन गतवासरे इंदिरा गांधी अंतरराष्ट्रीय विमानपत्तन स्थलस्य यात्रा कृता। तेन भणितं यत् प्रशासनं कोरोना विषाणोः निवारणाय वैज्ञानिकं पारंपरिकं च समेत्य संपूर्ण माध्यमेन प्रयासरतं विद्यते। Here, specifically to ensure that everything, to be convinced myself also that everything is running smoothly. And you must have also observed how smoothly and how coolly the things are being maintained in the most professional, I would say, meticulous manner. We are doing our utmost to ensure that in the most scientific and professional manner we take care of what is required to manage the situation arising out of the COVID-19 pandemic in the whole world. Thank you. सफदरजंग चिकित्सालये बुधवासरे एकस्य रुग्णजनस्य संदिग्धस्थितौ मृत्युः अभवत्। 23-वर्षीयः जनः कोरोना संक्रमणेन पीडितः आसीत्। एवं च बुधवासरे सिडनीतः समागतः आसीत्। शिरोवेदना कारणेन संदिग्धस्थितौ रात्रौ इंदिरा गांधी विमानपत्तनस्थलात् सफदरजंग चिकित्सालये प्रेषितः। संदिग्धजनस्य प्रतिदर्शमाध्यमेन प्रयोगशालायां निरीक्षणं प्रचलितम् आसीत्। संदिग्धः जनः कोरोना विषाणुना संक्रमित है आसीत् न वा एतस्य सम्प्रतिः पुष्टिः न जाता। Arrived at Delhi IGI airport on 18/3/2020, that is today, via flight number AI301, seat number 24A. On reaching airport, in his self-declaration form, he mentioned headache as chief complaint in APHO at 6:20 p.m.
ही वॉज रेफर्ड टू सफदरजंग हॉस्पिटल एंड पेशेंट रीच्ड एट सफदरजंग हॉस्पिटल एट अराउंड 9 PM. पैसेंजर वॉज टेकन टू 7th फ्लोर फॉर एडमिशन एंड इवेल्युएशन. When doctor reached his room, he was not found in the room. At the same time, another doctor coming out of the building at ground floor observed a body lying on the ground floor at around 9:15 PM. She immediately reported to authorities. However, person was found dead. कोरोना विषाणु संक्रमणस्य आपस्थितिम् अधिकृत्य केन्द्रीय मानव संसाधन विकास मंत्रालयेन अतीव महत्वपूर्णः आदेशः पारितः. केन्द्रीय उच्च शिक्षा सचिवेन अमित खरे वर्येण निगदितं यत् विश्वविद्यालय अनुदान आयोगस्य अखिल भारतीय प्रौद्योगिक शिक्षा परिषदः राष्ट्रीय शिक्षा अध्यापक शिक्षा परिषदः केन्द्रीय माध्यमिक शिक्षा परिषदः राष्ट्रीय पात्रता परिषदः एवं च राष्ट्रीय मुक्त विद्यालय शिक्षा संस्थानस्य 31 मार्च दिनांकं यावत् सम्पूर्णाः परीक्षाः स्थगिताः एवमेव परीक्षाणां मूल्यांकन प्रक्रिया अपि स्थगिता जाता. वी हैव डिसाइडेड दैट ऑल एग्जामिनेशंस CBSE NIOS एंड यूनिवर्सिटी एग्जाम्स दे आर रीशेड्यूल्ड and postponed till 31st of this month. Similarly, the evaluation work is also postponed till 31st of this month because there are certain competitive exams like JEE mains where students have to travel to different centers, many a times outside their cities. Therefore, the JEE main exam will be held a little later. It was to be held from the first week of April. That new date for JEE exam will be announced on 31st March after assessing the situation. दक्षेश नेतृभिः सह वार्तालापानन्तरं प्रधानमन्त्रिणा नरेन्द्रमोदिना दलविंशति नेतृभिः मेलनाय अभ्यर्थना कृता. कोरोना विषाणोः कृते प्रधानमन्त्रिणा कृतेयम् अभ्यर्थना सऊदी अरब देशेन प्रशंसिता. दलविंशेः अध्यक्षः सम्प्रति सऊदी अरब देशो विद्यते. देशेन अनेन आगामी सप्ताहे दृश्य श्रव्य सम्मेलन माध्यमेन सभा समायोजयिष्यते. प्रधानमन्त्रिणा नरेन्द्र मोदिना तत्रत्यः मूर्धा राजकुमारेण मोहम्मद बिन सलमानेन सह दूरवाण्या वार्ता कृता एवं च कोरोना निदानाय पारस्परिक सहभागितायाः उपरि चर्चितम्. फ्रांस देशे कोरोना संक्रमणेन संपूर्णे देशे गत चतुर्विंशति होराषु 89 नवीन मृत्यु प्रकरणानि संप्राप्तानि एवं च मृतकानां संख्या एधित्वा 64+200 अभवत्. फ्रांसस्य वरिष्ठ स्वास्थ्य अधिकारिणा पेरिसे निगदितं यत् एतत् संक्रमणं सम्प्रति गभीरायां स्थितौ संप्राप्तम्. फ्रांस देशे सम्प्रति संक्रमित प्रकरणानि 34+900 जातानि. इटली देशे अद्य कोरोना विषाणु संक्रमित जनेषु 75+400 जनाः मृताः. कस्मिन्नपि देशे एकस्मिन् दिवसे एव सर्वाधिक मृतानां अयम् आधिकारिकः दत्तांशो विद्यते. इदानीं यावत् इटली देशे 78+900 जनाः संक्रमणेन मृताः. चीन देशे 13+735 जनाः संक्रमिताः सन्ति. इतोपूर्वं रविवासरे इटली देशे एव 68+300 जनाः कालग्रसिताः. तत्रत्यः अधिकारिभिः नागरिकाः संयमधारणाय अभ्यर्थिताः. मेक इन इंडिया इत्यंतर्गतं रक्षा क्रय परिषदा भारतीय वायुसेनाय 83 तेजस विमानानां कृते क्रय सहमतिः प्रदत्ता. केन्द्रीय सुरक्षा मंत्री मंडलस्य समक्षं इतः परं प्रस्तावः संप्रस्तोष्यते. वार्ता संस्करणम् एतत् सम्पद्यते अधुना. अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः. भूयात् तावत् शुभं मंगलम्.